हिन्दुत्वदक्षा सबलानयज्ञा रक्षन्तु पृथ्वीं तरुणानृपालाः हिन्दुत्वनिष्ठा व्यवहारविज्ञा चातुर्ययुक्ता जनतापि भूयात् धनधान्यवती पृथ्वी राष्ट्रं सर्वसमृद्धिमत् सम्पत्प्रदः सुपर्जन्यो हिन्दवः सन्तु निर्भयाः सारोग्या हिन्दवः सर्वे सधना हिन्दवः सदा हिन्दुत्वाग्रहिणः सर्वे सापत्या सन्तु हिन्दवः परधर्मेषु विमुखा हिन्दुधर्माभिमानिनः हिन्दुत्ववादिनः सन्तु हिन्दवः सुखभागिनः पापघ्नीत्वादृशी नास्ति पापिनो मत्समानहि भवानि तव पुत्रेषु सपापेषु दयां कुरु यन्नाम्नां कीर्तनं नृणां सर्वपापानि निर्दहेत् नमनं सर्वदुःखघ्नं नमामः श्रीहरिं परम् गोपाल कृष्ण भगवान की जय सदानंदीचा उदयोस्तु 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 बोल भवानी की जय अंबा माता की जय हरये नमः हरये नमः हरये नमः।